सम्यग्न्यायकलापेन महता भारतेन च उपबृंहितवेदाय नमो व्यासाय विष्णवे। अथ ब्रह्मसूत्रेषु चतुर्थः प्रथमाध्याये द्वितीयाध्याये चतुर्थः पादः। तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवं हस्तादयस्तु स्थितेतो नैवं हस्तादयस्तु स्थितेतो नैवं हस्तादयस्तु स्थितेतो नैवं तथा प्राणाः अणवश्च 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 तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च तथा प्राणाः गौण्यसंभवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तगतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च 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 दोषस्तथा हि दर्शयति न दोषस्तथा हि दर्शयति न दोषस्तथा हि दर्शयति न दोषस्तथा हि दर्शयति प्राणश्च अणवश्च प्राणश्च तत्पूर्वकत्वाद्वाचः श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति अणवश्च श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति अणवश्च श्रेष्ठश्च नवायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति पंचवृत्तिर्मनोवद्व्यपदिश्यते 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 ज्योतिराद् अणुश्च ज्योतिराद्यधिष्ठानन्तु पूर्वस्मात् तदामननात् प्राणवता शब्दात् अणुश्च ज्योतिराद्यधिष्ठानन्तु तदामननात् प्राणवता शब्दात्
अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् तस्य च नित्यत्वात् तस्य च नित्यत्वात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् ज्योतिराद्यधिष्ठानं तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च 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 संज्ञामूर्तिक्लृप्तिस्तु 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 त्रिवत्कुर्वत उपदेशात् त्रिवत्कुर्वत उपदेशात् त्रिवत्कुर्वत उपदेशात् त्रिवत्कुर्वत उपदेशात् त्रिवत्कुर्वत उपदेशात् संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दवितरयोश्च मांसादिभौमं यथा शब्दमितरयोश्च मांसादिभौमं यथा शब्दमितरयोश्च मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः वैशेष्यात्तु तद्वादस्तद्वादः वैशेष्यात्तु तद्वादस्तद्वादः वैशेष्यात्तु तद्वादस्तद्वादः संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च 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 वैशेष्यात्तु तद्वादस्तद्वादः त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु तत्त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः
तथा प्राणाः गौण्यसम्भवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तकतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च श्रेष्ठश्च न वायुक्रिये पृथगुपदेशात् चक्षुरादिवत् सत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति पञ्चवृत्तिर्मनोवद्व्यपदिश्यते अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः तथा प्राणाः गौण्यसम्भवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तकतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च श्रेष्ठश्च न वायुक्रिये पृथगुपदेशात् चक्षुरादिवत् तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति पञ्चवृत्तिर्मनोवद्व्यपदिश्यते अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौम यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः तथा प्राणाः गौण्यसम्भवात् तत्प्राक्श्रुतेश्च तत्पूर्वकत्वाद्वाचः सप्तकतेर्विशेषितत्वाच्च हस्तादयस्तु स्थितेतो नैवम् अणवश्च श्रेष्ठश्च न वायुक्रिये पृथगुपदेशात् चक्षुरादिवत्तु तत्सहशिष्ट्यादिभ्यः अकरणत्वाच्च न दोषस्तथा हि दर्शयति पञ्चवृत्तिर्मनोवद्व्यपदिश्यते अणुश्च ज्योतिराद्यधिष्ठानन्तु तदा मननात् प्राणवता शब्दात् तस्य च नित्यत्वात् त इन्द्रियाणि तद्व्यपदेशादन्यत्र श्रेष्ठात् भेदश्रुतेर्वैलक्षण्याच्च संज्ञामूर्तिक्लृप्तिस्तु त्रिवत्कुर्वत उपदेशात् मांसादिभौमं यथा शब्दमितरयोश्च वैशेष्यात्तु तद्वादस्तद्वादः इति द्वितीयः पादः अथ तृतीयः पादः श्रीमते रामानुजाय नमः।